इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका वन्दना कश्यपः। मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् केन्द्रीय मन्त्रिमण्डलेन अर्बन चैलेंज इति कोषस्य अनुमोदनम् उच्च गुणवत्तायुक्तानि नगरीय मूलसौकर्याणि दास्यति। नगराणि च देशस्य आर्थिकवृद्धेः प्रमुखानि चालकानि भविष्यन्ति। आर्थिकविषयेषु मन्त्रिमण्डलीय समितिः असमराज्ये ब्रह्मपुत्रनद्याः अधः देशस्य प्रथम जलान्तर्गामी मार्गस्य रेलसुरङ्गेति परियोजनायाः निर्माणाय अनुमोदनं दत्तवती। विश्वे एतादृश्याः परियोजनायाः उदाहरणं केवलं द्वितीयमेव भविष्यति। गृहमन्त्री अमितशाहः देशस्य प्रथमं सेंट्रल बैंक डिजिटल मुद्रा आधारितां सार्वजनिक वितरण व्यवस्थाम् उद्घाटितवान्, येन वितरण व्यवस्थायां पारदर्शिता आनीयते। लोकसभायाः अध्यक्षः ओम बिरला वर्यः मंगलवासरे बांग्लादेशस्य नवनिर्वाचित सर्वकारस्य शपथग्रहण समारोहे भारतस्य प्रातिनिध्यं करिष्यति। अद्य सम्पूर्णे देशे महाशिवरात्रि उत्सवः भक्त्या धार्मिक उत्साहेन च आचर्यते। राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च जनान् अभिवन्दितवन्तः। अपि च पुरुषाणां T20 क्रिकेट विश्वकप इति क्रीडायाम् अद्य सायंकाले कोलंबो नगरे भारतं पाकिस्तानेन सह क्रीडिष्यति। वेस्ट इण्डीज अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी केन्द्रीय मन्त्रिमण्डलेन 1 लाख कोटि रूप्यकाणाम् अर्बन चैलेंज फंड इत्यस्य अनुमोदनं कृतेति वार्तायाः प्रशंसाम् अकरोत्। सामाजिक प्रसारमाध्यमे श्रीमोदी अवदत् यत् उच्च गुणवत्तायुक्त नगरीय मूल सौकर्य प्रदानाय कोष विपण्य वित्तस्य निज सहभागित्वस्य नागरिक केन्द्रीय परिष्काराणां च लाभं प्राप्स्यति। सः अवदत् यत् अयम् उपक्रमः नगराणि देशस्य आर्थिकवृद्धेः प्रमुखानि चालकानि करिष्यतीति। अर्बन चैलेंज फंड इति नागर कार्य मन्त्रालयस्य केन्द्र प्रायोजित योजना अस्ति, यस्याम् आहत्य केन्द्रीय साहाय्यं 1 लाख कोटि रूप्यकाणि अस्ति। अस्य कोषस्य उद्देश्यं स्थितिस्थापकानाम्, उत्पादकानां, सर्वसमावेशकानां, जलवायु प्रतिक्रियाशीलानां च नगराणां निर्माण अस्ति, येन ते देशस्य आर्थिकवृद्धेः अग्रिमचरणस्य प्रमुखचालकरूपेण स्थिताः भविष्यन्ति। अस्मात् चलायमान वित्तवर्षात् 30-31 वित्तवर्ष पर्यन्तं 30-33 पर्यन्तं विस्तृता कार्यान्वयन अवधिः अस्ति। असमराज्ये ब्रह्मपुत्रनद्याः अधः निर्मितस्य देशस्य प्रथम जलान्तर्गामी ट्विन ट्यूब रोड कम रेल टनल इति परियोजनायाः निर्माणाय केन्द्रेण साहाय्यम् अनुमोदितम्। इयं पादोन 34 प्रायः किमि दीर्घ चतुष्पथ अभिगम नियन्त्रित ग्रीनफील्ड सम्पर्केति परियोजना अस्ति, यस्मिन् नद्याः अधः पादोन 16 किमि दीर्घ ट्विन ट्यूब टनेल इति अन्तर्भवति। सा आर्थिककार्य मन्त्रिमण्डलीय समित्या अनुमोदिता अस्ति। कृषकाणां, पशुपालकानां, मत्स्यकारिणां च हितं सर्वेषु अन्ताराष्ट्रिय व्यापार समन्वयेषु रक्षितं भवेदिति सुनिश्चितं कृत्वा कृषि समुदायं प्रति नरेन्द्र मोदी सर्वकारस्य प्रतिबद्धतां केन्द्रीय गृहमन्त्री अमितशाहः पुनः दृढीकृतवान्। अद्य गुजरातस्य गान्धीनगरस्य महात्मा मन्दिरे देशस्य प्रथम केन्द्रीय बैंक डिजिटल मुद्रा इत्याधारितायाः सार्वजनिक वितरण व्यवस्थायाः उद्घाटनानन्तरं मन्त्री संबोधयन् आसीत्। यूरोपियन यूनियन के साथ हुए FTA और अमेरिकन ट्रेड डील दोनों समझौते में किसानों को पूर्णतया नरेंद्र मोदी जी ने सुरक्षित किया है। किसी को चिंता करने की जरूरत नहीं। मैं आज फिर से एक बार भारत के मछुआरों को, भारत के पशुपालकों को और भारत के किसानों को आश्वस्त करना चाहता हूं कि कभी भी आपके हितों के साथ समझौता भारतीय जनता पार्टी के नेता नरेंद्र मोदी कर ही नहीं सकते। मन्त्रिणा विश्वासः प्रकटितः यत्
नूतन डिजिटल टोकन इत्याधारित वितरण व्यवस्था सार्वजनिक वितरण व्यवस्थायाः अन्तः भ्रष्टाचारं निवारयिष्यति। वितरण प्रक्रियायाञ्च आवश्यकं पारदर्शिताम् आनयिष्यति। एतैः प्रयत्नैः 27 कोटिजनाः सफलतया दारिद्र्यरेखाम् अतिक्रमितवन्तः इति सूचयन् श्री शाह विगतदशके सर्वकारस्य दरिद्र समर्थक उपक्रमानपि अधोरेखितवान्। एक लीक प्रूफ सिस्टम प्रहलाद जी के नेतृत्व में मोदी जी के माध्यम से आज A leak-proof system is being dedicated to the nation today under the leadership of Prahlad ji and through Modi ji. I believe that with this system, the method of providing rations to the poor by our Ministry of Food and Supplies will completely eliminate corruption and food grains will start reaching the poor in a transparent manner. पारदर्शी तरीके से गरीबों को अनाज मिलने की शुरुआत हो। प्रिय श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सभायाः अध्यक्षः ओम बिरलावर्यः अस्य मासस्य 17 दिनाङ्के ढाकानगरे बांग्लादेश नेशनलिस्ट पार्टी इत्यस्य अध्यक्षकस्य तारिक रहमानस्य नेतृत्वे बांग्लादेशस्य नवनिर्वाचितस्य सर्वकारस्य शपथग्रहण समारोहे भारतस्य प्रतिनिधित्वं करिष्यति। विदेशमन्त्रालयः एकस्मिन् वक्तव्ये अवदत् यत् अस्मिन् महत्वपूर्णे कार्यक्रमे अध्यक्षस्य सहभागिता भारत बांग्लादेशयोः जनानां मध्ये प्रगाढां चिरस्थायिञ्च मैत्रीम् अधोरेखितयिष्यति। प्रधानमन्त्रिणा द्रौपदी मुर्मू इत्यनया उपराष्ट्रपतिना राधाकृष्णन वर्येण प्रधानमन्त्रिणा नरेन्द्र मोदिना च नागरिकेभ्यः महाशिवरात्र्याः शुभाशयाः प्रेषिता। राष्ट्रपतिः द्रौपदी मुर्मू वर्या स्वसन्देशे प्रार्थयत् यत् सर्वेषु नागरिकेषु भगवतः शिवस्य कृपा तिष्ठेत्, भारतञ्च प्रगतिपथे निरन्तरया प्रवर्तेति। उपराष्ट्रपतिः सामाजिकमाध्यमे अवदत् यत् काशीतः रामेश्वरं यावत् अयं पवित्र उत्सवः राष्ट्रस्य नैतिक्याः अविच्छिन्नायाः आध्यात्मिकतायाञ्च परम्परायाः सजीव प्रतीकरूपेण वर्ततेति। महादेवस्य पार्वतीदेव्याः च आशीर्वादः नागरिकेभ्यः सुखं समृद्धिः सुस्वास्थ्यञ्च आनयेदिति राधाकृष्णनवर्येण प्रार्थितम्। प्रधानमन्त्री स्वस्य सन्देशे आशा प्रकटिता यत् सर्वे नागरिकाः भगवतः शिवेन अनुग्रहीता सन्तु, देशः समृद्धेः शिखरे उपविष्टः भवेदिति च। सर्वकारेण प्रधानमन्त्री मार्गदुर्घटना पीडितः चिकित्सालयीयकरणम् अथ आश्वासित उपचारम् इति योजनायाः अभ्यासस्य घोषणा कृता अस्ति। योजनायाः अन्तर्गतं मार्गस्य कस्मिन् अपि वर्गे प्रत्येकं योग्यः मार्गदुर्घटनायाः पीडितः दुर्घटनायाः दिनाङ्कात् 7 दिनपर्यन्तं प्रतिहिंसितं 1,50,000 रूप्यकाणि यावत् साक्षात् धनस्य अधिग्राही भविष्यति। मार्गपरिवहन राज्यमार्ग मन्त्रालयः अवदत् यत् निर्णयोऽयं मार्गदुर्घटनायाम् अनन्तरं तत्कालीन चिकित्सा साहाय्य अभावेन न जनहानिः भवेदिति सुनिश्चितं कर्तुं सर्वकारस्य प्रतिबद्धताम् आवर्तयति। केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः ह्यः कोलकाता नगरे शिक्षक सम्मेलन समये तृणमूल कांग्रेस सर्वकारस्य उपरि कठोराक्रमणं कृतवान्। राज्यं प्रशासनं शिक्षकाणां विश्वासघातं करोति इति सः आरोपयन् टीएमसी इत्यस्य शासनकाले शिक्षाक्षेत्रं सर्वाधिकतया बाधितम् अभवत् इत्यपि सः आरोपितवान्। प्रधानमन्त्री नरेन्द्र मोदी श्वः नवदेहल्याम् इंडिया AI इम्पैक्ट एक्सपो 2026 इत्यस्य उद्घाटनं करिष्यति। 5 दिवसीयां प्रदर्शनीं इंडिया AI इम्पैक्ट समिति 2026 इत्यस्य पार्श्वे आयोजितं भवति, यत्र क्रियमाणस्य आर्टिफिशियल इंटेलिजेंस इत्यस्य राष्ट्रिय प्रदर्शनरूपेण कार्यं करिष्यति। पुरुषाणां T20 क्रिकेट विश्वकप इति क्रीडायाम् अद्य सायंकाले कोलंबो नगरे बहुप्रतीक्षितायां ग्रुप ए इत्यस्य स्पर्धायां भारतं पाकिस्तानेन सह क्रीडिष्यति। वेस्ट इण्डीज देशः नेपालदेशं 9 क्रिकेट इत्यनेन पराजितः इति वार्ताः।